सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः आपदामपहर्तारं दातारं सर्वसम्पदां श्रीरामं भूयो भूयो नमाम्यहम् यस्यद्वरदवक्त्रात्याः पारिषद्याः परश्रितं विश्वक्सेनं तमाश्रये सूत्राणामन्यगुप्तानां नेत्रं यच्च स्थिरीकृतं नारायणः पिता यस्य माता हरिप्रिया श्रीलक्ष्मी नारायणाभ्यां नमः चत्रिकश्यपेभ्यो नमः ॐ भगवतो बलेना भगवतस्तेजसा भगवतानुगृहीतो भगवन्ध्यात्मा भगवाननुमन्यताम् अपक्रामन्तु भूतानि पिशाचा प्रेतगुह्यकाः अपसर्पन्तु ये भूता भूरि संस्थिताः आचरमन्त्रस्य पृथिव्याः मेरुपृष्ठर्षिः सुतरञ्छन्दः श्रीकूर्मो देवता आसने विनियोगः पृथ्व्यया देवित्वं विष्णुनाधृतः अशेषनेतारमनन्तं कूर्मरूपिणम् आतरस्य विशद्यर्थमात्मानं भजे अम्मन्ताधराय नमः यं योगाधराय नमः कूर्माधाय नमः परब्रह्मर्षिः दैवेयायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपोज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो श्री महाविष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीवेङ्कटाचलक्षेत्रस्य पश्चिमदिग्भागे अस्मिन् क्षेत्रे वर्तमानव्यावहारिकचान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये श्रीमतो विश्वावसुनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाखमासे शुक्लपक्षे सप्तम्यां शुभतिथौ वासरस्तु भानुवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुण विशेषण विशिष्टायामस्यां शुभतिथौ अस्य देवदेवस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तरहितस्य परव्यूह विभवान्तर्याम्यर्चा स्वरूपेषु अर्चारूपधारिणः श्रीवेङ्कटेश्वर स्वामिने नमः दिव्यानुग्रहकटाक्ष फलसिद्ध्यर्थं लोककल्याणार्थं लोके वेदोक्त हैन्दव धर्म रक्षणार्थं एवञ्च अत्रागतानामेतेषां सर्वेषां सह कुटुम्बानां क्षेमस्थैर्य विजय वीर्य अभज आयुरारोग्याभिवृद्ध्यर्थं सकल फलावाप्त्यर्थमद्य सायंकाले क्रियमाणस्वामिनः दिव्य वैवाहिक महोत्सवाङ्गत्वेन अद्य प्रातःकाले क्रियमाणस्वामिनः पंचामृत अभिषेकाख्ये कर्मणि सर्वोपकरण द्रव्यशुद्ध्यर्थं कर्माप्युदयार्थं सर्वत्र प्रोक्षणार्थं सुपुण्याहं करिष्यन्नादौ निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्सेन आराधनं करिष्ये ओम विश्वक्सेनं सकलभूत प्रौढसैन्यादिनाथं मुद्राचक्रे करतलयुते शशिकदण्डोपदाम् एकस्यां समयमगलं मेघवस्त्रं सर्वाङ्गं न्याये देवं विजयनं सूत्रवत्याधमेन ओम